अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। परम् अशेषचिरचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्तकल्याणनिधये विष्णवे नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत्परोपाध्यालीढं विवशमशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमो येनापास्तं स हि विजयते यामुनमुनिः। वेदानाम् अर्थबोधकत्व शक्त्या प्रामाण्यं यत् उपपादितम् अस्तु। वेदानां तु अर्थबोधकत्वशक्त्या एव प्रामाण्यं, तदपि अङ्गीकुर्मः। अयं वेदः शब्दराशिः, अतः केनापि पुरुषेण तस्य शब्दस्य वाक्यस्य एवञ्च गद्यात्मकभागस्य मन्त्रात्मकभागस्य निर्माता तु स्यादेव खलु। अतः पुरुषनिर्मित एव वाक्यविशेषः इति तद्दृष्ट्या वेदानां पौरुषेयत्वशङ्का या जायते तत्परिहारार्थं तत्समाधानार्थम् उपपादयति। एवं बोधकानां पदसङ्घातानां संसर्गविशेषबोधकत्वेन वाक्यशब्दाभिधेयानाम् उच्चारणक्रमो यत्र पुरुषबुद्धिपूर्वकः ते पौरुषेया शब्दा इत्युच्यन्ते। यत्र तु तदुच्चारणक्रमः पूर्वपूर्वोच्चारणक्रमजनितसंस्कारपूर्वकः सर्वदा अपौरुषेयास्ते च वेदाः इत्युच्यन्ते। एतदेव वेदानाम् अपौरुषेयत्वं नित्यत्वं च। यत्पूर्वपूर्वोच्चारणक्रमजनितसंस्कारेण तमेव क्रमविशेषं स्मृत्वा तेनैव क्रमेण उच्चार्यमाणत्वं तेन ते च आनुपूर्वीविशेषेण संस्थिताः अक्षरराशयो वेदाः ऋग्यजुस्सामाथर्वभेदभिन्ना अनन्तशाखा वर्तन्ते। ते च विध्यर्थवादमन्तरूपा वेदाः परब्रह्मभूत नारायणस्वरूपं तदाराधनप्रकारम् आराधितात् फलविशेषं च बोधयन्ति। परमपुरुषवत् तत्स्वरूप तदाराधन तत्फलज्ञापक वेदाख्यशब्दजातं नित्यमेव। वेदानाम् अनन्तत्वात् दुरवगाहत्वाच्च परमपुरुषनियुक्ता परमऋषयः कल्पे कल्पे निखिलजगदुपकारार्थं वेदार्थं स्मृत्वा विध्यर्थवादमन्त्रमूलानि धर्मशास्त्राणि इतिहासपुराणानि च चक्रुः। लौकिकाश्च शब्दाः वेदराशेः उद्धृत्यैव तत्तदर्थविशेषनामतया पूर्ववत् प्रयुक्ताः पारम्पर्येण प्रयुज्यन्ते। ननु च वैदिका एव सर्वे वाचकाः शब्दाश्चेच्छन्दस्येवं भाषायामेवम् इति लक्षणभेदः कथमुपपद्यते उच्यते। तेषामेव शब्दानां तस्यामेवानुपूर्व्यां वर्तमानानां तथैव प्रयोगः
अन्यत्र प्रयुज्यमानानाम् अन्यथा इति न कश्चित् दोषः। एवं बोधकानां पदसङ्घातानां संसर्गविशेषबोधकत्वेन वाक्यशब्दाभिधेयानाम् उच्चारणक्रमः। वेदः अक्षरराशिः, अक्षरराशीणां समन्वयेन पदराशिः भवति। पदराशिसमन्वयः तदपि संसर्गविशेषाधारेण, नाम अयं शब्दः तदुत्तरवर्तिप्रत्ययः, अग्रिमः शब्दः तदुत्तरवर्तिप्रत्ययः इति पूर्वपद अनन्तरवर्तिप्रत्ययः अनन्तरपदवर्तिप्रकृतौ अन्वयं प्राप्नोति। एवं विभिन्नसम्बन्धेन तत्रापि सस्वामिभावसम्बन्धेन अथवा नित्यत्वसम्बन्धेन अथवा तत्र तत्र विद्यमाननिरूपकत्वादिसम्बन्धेन तत्र अन्वयं प्राप्नोति। अतः सम्बन्धविशेष आधारेणैव पदं पदान्तरेण सह सम्बद्धं भवति। एतादृश तदपि आकाङ्क्षादियुक्तमपि भवति, तात्पर्ययुक्तमपि भवति। एवञ्च विशिष्टक्रमेणैव सः शब्दः शब्दान्तरेण सम्बन्धं प्राप्नोति। एवं प्राप्य विद्यमानं तत् वाक्यं पदसङ्घातरूपं, पदसमूहरूपम् इत्यर्थः। तदेव उपपादयन्ति। संसर्गविशेषबोधकत्वेन पदसङ्घातानां वाक्यशब्दाभिधेयत्वम्। संसर्गविशेषाधारेण पदसङ्घातं भवति। ये केचन शब्दाः प्रयुक्ताः ते सर्वेपि पदसङ्घातरूपाः न भवन्ति। पदसङ्घातरूपा भवेयुः, परन्तु वाक्यरूपेण तु न भवति। वाक्यं तदेव भवति यत्र संसर्गविशेषबोधकत्वेन पदसङ्घातो भवति। अतः तदानीं तद्वाक्यं तद्वाक्यशब्दाभिधेयं तस्य उच्चारणक्रमः तदेव खलु विधिमन्त्रनामरूप नामधेयादिरूपेण श्रुतिरूपेण अस्मत्पुरतः प्रयुज्यमानः वर्तते। अयम् उच्चारणक्रमः पुरुषबुद्धिपूर्वकः चेत् पौरुषेयः, पुरुषबुद्धिपूर्वकः न भवति चेत् सः पौरुषेयः न। पौरुषेयशब्दस्य पुरुषनिर्मितम् इत्येतावदेव न, अपि तु पुरुषबुद्धिपूर्वकत्वं तत्र ज्ञेयम्। यत्र पुरुषबुद्धिपूर्वकः ते एव पौरुषेयाः शब्दाः इत्युच्यन्ते। यत्र पुरुषबुद्धिपूर्वकत्वं नास्ति सः वाक्यविशेषः वेदः इत्युच्यते। यत्र तदुच्चारणक्रमः पूर्व उच्चारणक्रमजनितसंस्कारपूर्वकः भवति। पुरुषबुद्धिपूर्वकः नास्ति, परन्तु कश्चन संस्कारविशेषेण जायते। स च संस्कारः पूर्व उच्चारितक्रमजनितसंस्कारः। पूर्वजैः तत्पूर्वजैः एवं रूपेण सः क्रमरूपेण अस्माकं सविधे ईषदपि तत्र वाक्ये भेदादिकं न प्राप्नोति, तथा याति स एव वेदः इत्येवं रूपेण उच्यते। दर्शयन्ति पूर्व उच्चारणक्रमजनितसंस्कारपूर्वकः सः अपौरुषेयः इत्युच्यते। अस्माभिरपि वेदवाक्यानां सन्तारूपेण उच्चारण अनुच्चारणक्रमरूपेण उपदेशद्वारा एव प्राप्यते। प्राप्तं तद्वाक्यं यथा अस्मत्कृते उपदिष्टं तथैव आवृत्त्यादिकं क्रियते। तदावृत्त्यादिकं केन आधारेण क्रियते? आचार्येण उक्तं तस्य अनुच्चारणं कृतं
सः संस्कारः एवमेव अवतिष्ठते, तत्संस्कार आधारेण तथैव वाक्यप्रयोगः क्रियते। सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन्। तत्र ईषदपि स्वरभेदः अपि यथा न भवेत्। उदात्तानुदात्तादि स्वरसहितरूपेण सकार शकार हकार अल्पप्राण महाप्राणादीनामपि उच्चारणक्रमः यथा शिक्षाग्रन्थादिषु उपदिष्टक्रमेण पूर्व आचार्यैः अभ्यासः कृतः, तदभ्यास अनुगुणरूपेणैव छात्रः अपि नाम उपदेशप्राप्ता यो वर्तते सोऽपि अभ्यासं करोति, एवमेव तस्य परिरक्षणं करोति। नाम पदभेदोऽपि कुत्रापि अक्षरभेदोऽपि कुत्रापि यथा न भवेत् तथा तादृश उपदेशक्रमेण तस्य परिरक्षणं क्रियते। तदानीं पूर्वसंस्कारजनित उच्चारणक्रमः अपि तथैव परिरक्षितो भवति। अतः एषः पुरुषबुद्धिपूर्वकः नास्ति। पुरुषबुद्धिपूर्वकश्चेत् पूर्वजाः अपि मध्ये मध्ये कुत्रचित् तत्र विद्यमानदोषादिकं वा किमपि वा आलोक्य अथवा स्वबुद्धि अनुगुणत्वेन रूपेण पदानां योजनादिकं वा अक्षराणां योजनादिकं वा कुर्युः। एवञ्च कर्तुम् अवकाशोऽपि नास्ति, न कुर्वन्त्यपि। अतः यः उच्चारणक्रमः संस्कारजनित क्रमजनितसंस्कारपूर्वकः समागतः सः वेदः अपौरुषेयः इत्युच्यते। सः शब्दराशिः अपौरुषेयः इत्युच्यते। नाम पुरुषबुद्धिपूर्वकः यः न भवति उच्चारणक्रमविशेषजनितवाक्यविशेषः सः वेदः, सः अपौरुषेयः। तत्तादृशाः एव अपौरुषेयाः वेदाः इत्युच्यन्ते। एतदेव वेदानाम् अपौरुषेयत्वम्। अनेन वेदस्य अपौरुषेयत्वमपि रक्षितं, वेदस्य नित्यत्वमपि रक्षितं। पूर्वजनितसंस्कारविशेषेणैव तद्वाक्यम् एवमेव आयाति। अतः यत्र क्वापि तद्वाक्येऽपि भेदः किमपि न भवति, येन केनापि उच्चार्य समारब्धः इत्येवं रूपेणापि नास्ति। अतः सः वेदः अपि पूर्णरूपेण प्रवाहरूपेण नित्यः एव। नित्यत्वं यत् पूर्व उच्चारणक्रमजनितसंस्कारेण तमेव क्रमविशेषं स्मृत्वा तेनैव क्रमेण उच्चार्यमाणत्वं। क्रमविशेषमपि स्मृत्वा तेनैव क्रमेण। क्रमविशेषस्मरणे दोषो भवति चेत् आचार्यः तं शिक्षयति। अतः तत्क्रमविशेषस्मरणं छात्रस्य कृते अध्येतुः एवमेव भवति। अतः तथैव वाक्यप्रयोगं करोति, तत्र ईषदपि स्वरभेदमपि न करोति। एतादृशरूपेण समागत उच्चार्यमाणत्वं यद्वर्तते तत् तस्य नित्यत्वम् अपौरुषेयत्वम् उभयमपि साधयति इत्यर्थः। ते च आनुपूर्वी विशेषेण संस्थिताः अक्षरराशयो वेदाः, ते एव वेदाः इत्युच्यन्ते। ऋग्यजुस्साम अथर्वादिरूपेण विद्यमानाः। कियत्यः इति चेत् अनन्ता वै शाखाः, अनन्ता वै वेदाः। अतः तस्य शाखा प्रशाखादिकमपि अनन्तम्। अतः अनन्तशाखारूपेण विद्यमानाः इमे वेदाः। तत्र उच्यते सहस्रशाखा सामवेदः इत्येवं रूपेण। अष्टोत्तरशतशाखाः यजुर्वेदः इत्येवं रूपेण उच्यते। एवं रूपेण अनेक अनन्तशाखाविशिष्टरूपेण विद्यमानः अयं वेदः सः नित्यः। एवञ्च आनुपूर्विविशेषेण परम्परया समागतः विद्यमानः अयमपि नित्यः एव अपौरुषेयः अपि।
ते च आनुपूर्वीविशेषेण संस्थिताः अक्षरराशयः वेदाः ऋग्यजुः साम अथर्वभेदभिन्नाः अनन्तशाखाः वर्तन्ते। अनन्तास्वपि शाखासु वेदः कथं वर्तते चेत् वाक्यविशेषेण रूपेण वर्तते। तद्वाक्यं कीदृशम् इति चेत् प्रमुखरूपेण विद्यमानं विधिवाक्यं, कुत्रचित् मन्त्रवाक्यं, विधि मंत्र नामधेयादिरूपेण उच्यते। आनुपूर्वीविशेषेण अर्थवादादिरूपेण मंत्ररूपेण च वेदाः परब्रह्मभूत नारायणस्वरूपं प्रतिपादयति। वेदस्य अन्तभागे स्वरूपं प्रतिपादयति, वेदस्य आदिमभागे तस्य आराधनक्रमं प्रतिपादयति। अतः कर्माराध्यत्वेन रूपेण पूर्वकाण्डे परमपुरुषस्य प्रतिपादनं, ज्ञानाराध्यत्वेन परमपुरुषस्य उत्तरकाण्डे प्रतिपादनम्। अतः सम्पूर्णस्य वेदस्य तात्पर्यं किमिति चेत् परमपुरुषप्रतिपादनं, तत्स्वरूपप्रतिपादनं, तदुपासनप्रतिपादनं, तदाराधनप्रतिपादनम्। एवञ्च विषयः परमपुरुषः नारायणः एव। वेदैकप्रतिपाद्यः नारायणः, वेदस्य सर्वस्यापि तात्पर्यं परं ब्रह्म इत्यर्थः इति। अतः तदाराधनप्रकारम् आराधितात् फलविशेषं च बोधयन्ति। आराधनप्रकारमपि वक्ति, आराधनं करोति चेत् तत्कृते फलादिकमपि भवति। तदेव अग्निहोत्रादिना स्वर्गादिफलं प्राप्नोति इत्यादिरूपेण उपपादनादिकम् अपि अस्ति। परमपुरुषवत् तत्स्वरूप तदाराधन तत्फलज्ञापक वेदाख्य शब्दजातं तत् नित्यमेव परब्रह्म प्रतिपादकरूपेण विद्यमानं तत् परब्रह्मस्वरूपरूपेणैव वर्तते इति कृत्वा तत् वेदराशिरूपेण परिदृश्यमानं तत् नित्यमेव। वेदः अपौरुषेयः अपि एवञ्च नित्यः अपि सः वेदः। वेदानाम् अनन्तत्वात् दुरवगाहत्वाच्च वेदाः अनन्ताः। ते च अक्षरराशिग्रहणपूर्वकं तस्य संरक्षणम् अभ्यासक्रमेण तस्य अपौरुषेयस्य वेदस्य परिरक्षणम् एतत् सर्वं तु एते कुर्वन्त्येव। तथापि स च वेदराशिः नित्यरूपेण विद्यमानः दुरवगाहः। राधेकृष्ण अप्रोप्यस्य दुरवगाहः दुःखेन अवगाहयितुं शक्यः। नाम महता प्रयासेनैव तद्गत अर्थतत्त्वस्य ग्रहणं कर्तव्यं। तर्हि कश्चन सुलभः उपायः भवेत्। तदर्थं परमर्षयः इतिहासपुराणादीनाम् आरचनमकुर्वन्। परमर्षयः कल्पे कल्पे तदपि यद्यपि यो वेदः वर्तते तत् तादृश आनुपूर्वी विशेषरूपेणैव विद्यमानम् एते ध्यानासक्ताः भूत्वा तद्वाक्यादिकं साक्षात्कृत्य अस्मत्कृते उपदिशन्ति। एकं तु तदस्त्येव। तद्विना कल्पे कल्पे एते महर्षयः तस्य वेदराशेः दुरवगाहत्वात् अनन्तत्वाच्च पुराण इतिहासादिरूपेण तस्य उपबृंहणरूपेण तदुक्त अर्थतत्त्वस्य विस्तारं कृत्वा अस्मत्कृते तेनैव क्रमेण बोधयन्ति। वेदार्थं स्मृत्वा विद्यर्थमन्त्रमूलानि धर्मशास्त्राणि इतिहासपुराणानि च चक्रुः। वेदार्थस्मरणपूर्वकं तदर्थविस्तारार्थम् अर्थबोधनार्थं सुलभेन मार्गेणैव यथा अस्मत्कृते बोधः भवेत् तदर्थविस्तारं धर्मशास्त्रम् इतिहासः पुराणानि इत्यादिरूपेण चक्रुः। अतः
यथा वेदस्य प्रामाण्यं तथैव तदुपब्रह्मणरूपेण विद्यमान इतिहासपुराणादीनां धर्मशास्त्रादीनां स्मृतिग्रन्थादीनामपि तथैव प्रामाण्यम्। अतः लौकिक एवं चेत् लौकिकाः शब्दाः के? एते लौकिकाः शब्दाः अपि वेदादेव उद्धृताः। मूलरूपेण शब्दराशिः वेदः अपौरुषेयः यो वर्तते तदेव मूलमेतत् कृते। तदाधार यतो अनन्ता वै वेदाः, तन्मूलेनैव इतिहासपुराणादिकं निखिलमपि आगतं। तर्हि ये परं लौकिकाः शब्दाः इदानीं वर्तन्ते तेऽपि शब्दाः तस्मादेव समुद्भूताः समागताः। परन्तु एतेषां लौकिकानां शब्दानाम् आरचनं वयं कुर्मः। तत्र पूर्व आनुपूर्व्यादि संस्कार आधारेण स्मरणादिकं तु नापेक्षितम्। अतः एते शब्दाः लौकिकाः इत्येवं रूपेण उच्यन्ते। अस्माकम् आकाङ्क्षादिज्ञान आधारेण एतद्वाक्यादिकम् आयाति। अतः एते लौकिकाः शब्दाः, ते वैदिकाः शब्दाः। लौकिकाश्च शब्दाः वेदराशेः उद्धृत्यैव तत्तदर्थविशेषनामतया पूर्ववत् प्रयुक्ताः पारम्पर्येण प्रयुज्यन्ते। पूर्ववत् अत्रापि पूर्ववत् प्रयोगः अपि अस्ति, परम्परा अपि अस्ति, परन्तु तस्मादेव उद्धृत्य प्रयुक्ताः इमे शब्दाः। तत्तदर्थविशेषनामतया गोत्वादिशब्दाः अपि एवमेव, गवादिशब्दाः अपि एवमेव। ननु च वैदिका एव सर्वे, अतः एव उक्तं ते एव वैदिकाः, ते एव लौकिकाः, ये एव वैदिकाः इति। लौकिकशब्दाः अपि ते एव, के? ये वैदिकाः ते एव। अतः तस्मादेव आगताः, तदुद्भवाः, तदाधाराः एव इत्यर्थः। अतः लौकिकवैदिकानां मध्ये तावान् भेदः नास्ति। अतः एतेपि शब्दाः वेदोक्त अक्षरराशेः आधारेणैव आगताः। अतः पारम्परिकाणाम् एतेषाम् आचार्यवचनानां, ग्रन्थादिषु आचार्यवचनानामपि तावत् प्रामाण्यं अर्थविस्तारस्यैव ते मनसि निधाय वाक्यप्रयोगादिकं कुर्वन्ति। अतः ननु च वैदिका एव सर्वे वाचकाः शब्दाश्चेत् छन्दस्येवं भाषायामेवमिति लक्षणभेदः कथमुपपद्यते? सर्वेपि शब्दाः वैदिकाः एव अभवश्चेत् छन्दसि भाषायां नाम वेदे, छन्दः चेत् वेदः, एवञ्च भाषायाम् इति लौकिकवाक्ये इत्येवं रूपेण भेदकल्पनं व्याकरणादिशास्त्रेषु क्रियते खलु, तत् किमर्थं तर्हि? तदपेक्षितं वा इत्येवं रूपेण चोद्यं करोति चेत् तदानीं वक्ति तेषामेव शब्दानां तस्यामेव आनुपूर्व्यां वर्तमानानां प्रयोगः वैदिकः। वैदिकशब्दे सः आनुपूर्वीविशेषः, स्वरविशेषः, उच्चारणविशेषः सर्वोऽपि परिरक्षितो भवति। सः वैदिकः शब्दः। लौकिकशब्दे तादृश आनुपूर्वीविशेषो वा स्वरविशेषो वा तत्तादृश एव भवेत् इत्येवं रूपेण नियमः नास्ति। अन्यत्र प्रयुज्यमानानाम् अन्यथा, नाम तत्तादृश आनुपूर्वीविशेषः एव अपेक्षितः इति नास्ति। तत् सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन्। तत्र प्रयोगः एवमेव भवति, परमे व्योमन् यो वेद निहितं गुहायां निहितं यो वेद इत्यादिरूपेण भिन्नभिन्नरूपेण वाक्यस्य अन्वयानुगुणप्रयोगादिकं कर्तुं न शक्यते। ते एव वैदिकाः शब्दाः। आनुपूर्वविशेषोऽपि तादृशः एव, स्वरविशेषोऽपि तादृशः एव। अतः सः वैदिकः शब्दः इत्येवं रूपेण भवति, एषः लौकिकः शब्दः इत्येवं रूपेण भवति। आनुपूर्वविशेषोऽपि
स्वरविशेषोऽपि तत्तादृश एव भवेदित्येवं रूपेण नियमो नास्ति अत्र वैदिकलौकिकशब्देषु। लौकिकशब्दाः अपि ते एव, तथापि तेषु तत्तादृशसंस्कारविशेषादिकं तदाधारेण तद्वाक्यानाम् आनुपूर्विविशेषपुरस्सरं परिरक्षणादिकं प्राप्त्यादिकं नास्ति इति सः लौकिकः शब्दः इत्येवं रूपेण उच्यते इति अनयोर्मध्ये भेदोऽपि अस्माभिः ग्राह्यः। एवञ्च वेदः नित्यः, वेदः अपौरुषेयः अपि इत्येवं रूपेण स्फुटरूपेण अवगतं भवति। एवं बोधकानां पथसङ्घातानां संसर्गविशेषबोधकत्वेन वाक्यशब्दाविधेयानाम् उच्चारणक्रमो यत्र पुरुषबुद्धिपूर्वकः ते पौरुषेयाः शब्दाः इत्युच्यन्ते। यत्र तु उच्चारणक्रमः पूर्वपूर्वोच्चारणक्रमजनितसंस्कारपूर्वकः सर्वदा अपौरुषेयाः ते च वेदाः इत्युच्यन्ते। एतदेव वेदानाम् अपौरुषेयत्वं नित्यत्वं च यत् पूर्वपूर्वोच्चारणक्रमजनितसंस्कारेण तमेव क्रमविशेषं स्मृत्वा तेनैव क्रमेण उच्चार्यमाणत्वं ते च आनुपूर्वीविशेषेण संस्थिताः अक्षरराशयो वेदाः ऋग्यजुस्सामथर्वभेदभिन्नाः अनन्तशाखा वर्तन्ते। ते च विध्यर्थवादमन्त्ररूपवेदाः परब्रह्मभूतनारायणस्वरूपं तदाराधनप्रकारम् आराधितात् फलविशेषं च बोधयन्ति। परमपुरुषवत् तत्स्वरूप तदाराधन तत्फलज्ञापकवेदाख्यं वेदाख्यशब्दजातं नित्यमेव। वेदानामनन्तत्वात् दुरवगाहत्वाच्च परमपुरुषनियुक्ताः परमर्षयः कल्पे कल्पे निखिलजगदुपकारार्थं वेदार्थं स्मृत्वा विध्यर्थवादमन्त्रमूलानि धर्मशास्त्राणि इतिहासपुराणानि च चक्रुः। लौकिकाश्च शब्दाः वेदराशेरुद्धृत्यैव तत्तदर्थविशेषनामतया पूर्ववत् प्रयुक्ताः पारम्पर्येण प्रयुज्यन्ते। ननु च वैदिकाः एव सर्वे वाचकाः शब्दाश्चेत् छन्दस्येवं भाषायामेवम् इति लक्षणभेदः कथमुपपद्यते उच्यते। तेषामेव शब्दानां तस्यामेव आनुपूर्व्यां वर्तमानानां तथैव प्रयोगः अन्यत्र प्रयुज्यमानानाम् अन्यथा इति न कश्चित् दोषः। तदग्रे वेदार्थसङ्ग्रहग्रन्थस्य उपसंहारघट्टः। अत्र वेदार्थसङ्ग्रहे ब्रह्मस्वरूपप्रतिपादनं यत्कृतं तत् सिद्धवस्तुरूपेण परं ब्रह्म साध्यं नास्ति। यथा स्वर्गादिकं साध्यं तदर्थं यज्ञयागादिकर्मक्रमविशेषाः उपपाद्यन्ते। एवं ब्रह्म साध्यं नास्ति, सिद्धब्रह्मस्वरूपं यद् ब्रह्म यद्वर्तते तस्य उपासनादिमार्गेण साक्षात्कारार्थं प्रयत्नः उपासकैः क्रियते। अतः वेदार्थसङ्ग्रहे यत् मुख्यरूपेण उपवर्णितं परब्रह्म स्वरूपं यत् वर्तते तत् सिद्धरूपमेव इति तद्विषयं पुनः अपि अत्र उपादाय ग्रन्थस्य उपसंहारं कृत्वा दर्शयति अग्रिमग्रन्थभागत्रयेण। तदिदानीम् ईषदिव आलोकयामः। आदौ तद्ग्रन्थभागस्य पारायणम्।
एवम् इतिहासपुराणधर्मशास्त्रोपबृंहितसाङ्गवेदवेद्यः परब्रह्मभूतो नारायणः निखिलहेयप्रत्यनीकः सकलेतरविलक्षणोऽपरिच्छिन्नज्ञानानन्दैकस्वरूपः स्वाभाविकानवधिकातिशयासङ्ख्येयकल्याणगुणगणाकरः स्वसङ्कल्पानुविधाय स्वरूपस्थितिप्रवृत्तिभेदचिदचिद्वस्तुजातः अपरिच्छेद्य स्वरूपस्वभावानन्तमहाविभूतिनानाविधानन्तचेतनात्मकप्रपञ्चलीलोपकरणः इति प्रतिपादितम् सर्वं खल्विदं ब्रह्म ऐतदात्म्यविदं सर्वं तत्त्वमसि श्वेतकेतो येन मे केवलन्त्यग्निं मरुतोऽन्ये प्रजापतिम् इन्द्रमेके परे प्राणमपरे ब्रह्म शाश्वतम् ज्योतिंषि शुक्लानि च यानि लोके त्रयो लोका लोकपालास्त्रयी च त्रयोऽग्नयश्चाहुतयश्च पञ्च सर्वे वेदा देवकीपुत्र एव त्वं यज्ञस्त्वं वषट्कारस्त्वमोङ्कारः परं तपः व्रतधामा वसुः पूर्वो वसूनां त्वं प्रजापतिः जगत्सर्वं शरीरं ते स्थैर्यं ते वसुधातलम् अग्निः कोपः प्रसादस्ते सोमः श्रीवत्सलक्षणः ज्योतिंषि विष्णुर्भुवनानि विष्णुः वनानि विष्णुर्गिरयो दिशश्च नद्यः समुद्राश्च स एव सर्वं यदस्ति यन्नास्ति च विप्रवर्य इत्यादि सामानाधिकरण्यप्रयोगेषु सर्वैः शब्दैः सर्वशरीरतया सर्वप्रकारं ब्रह्मैवाभिधीयते इति चोक्तम् सत्यसङ्कल्पं परं ब्रह्म स्वयमेव बहुप्रकारं स्यामिति सङ्कल्प्य अचित्समष्टिरूपमहाभूतसूक्ष्मवस्तु भोक्तृवर्गसमूहं च स्वस्मिन् प्रलीनं स्वयमेव विभज्य तस्मात् भूतसूक्ष्माद्वस्तुनो महाभूतानि सृष्ट्वा तेषु च भोक्तृवर्गमात्मतया प्रवेश्य तैश्चिदचिदधिष्ठितैः महाभूतैः अन्योन्यसंसृष्टैः कृत्स्नं जगद्विधाय स्वयमपि सर्वस्यात्मतया प्रविश्य परमात्मत्वेनावस्थितं सर्वशरीरं बहुप्रकारमवतिष्ठते यदिदं महाभूतसूक्ष्मं वस्तु तदेव प्रकृतिशब्देनाभिधीयते भोक्तृवर्गसमूहः एव पुरुषशब्देन उच्यते तौ च प्रकृतिपुरुषौ परमात्मशरीरतया परमात्मप्रकारभूतौ तत्प्रकारः परमात्मैव प्रकृतिपुरुषशब्दाभिधेयः सो कामयता बहुस्यां प्रजायेति तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सत्यच्यत्यभवत् निरुक्तं च निलयनं च विज्ञानं च सत्यं चार्धं च सत्यमभवत् इति पूर्वोक्तं सर्वम् अनवयवश्रुत्या व्यक्तं सर्वम् अनया श्रुत्या वा अनयैव श्रुत्या व्यक्तं हेतुं पठतु इतिहासपुराणधर्मशास्त्रादि उपबृंहितसाङ्गवेदवेद्यः वेदवेद्यः नारायणः केवलं वेदवेद्यः नास्ति साङ्गवेदवेद्यः षडङ्गसहितवेदप्रतिपाद्यः परमपुरुषः उपबृंहणभूतपुराण इतिहासादिष्वपि प्रतिपाद्यः परमपुरुषः एव यतोहि वेदस्यैव उपबृंहणरूपेण वर्तते
वेदस्यैव अयं विस्तारः तर्हि वेदस्य यः प्रतिपाद्यः स एव तस्यापि वेदार्थविशदीकरणार्थमेव खलु आगताः तदर्थबोधनार्थमेव खलु अङ्गानि अपि समागतानि शिक्षा व्याकरणं छन्दः निरुक्तं ज्योतिषम् इत्यादीनि अतः सांग सोपब्रह्मण सांग वेद प्रतिपाद्यः परमपुरुषः उपब्रह्मण शब्देन इतिहास पुराणादिकं धर्मशास्त्रादिकम् अतः आहत्य 14 विद्या प्रतिपाद्यः अपि परमपुरुषः एव वेदवेद्यः परब्रह्मभूतः नारायणः अत्र अग्रे प्रतिपादितं तत्र अन्वयः नारायणः कीदृशः अत्र प्रतिपादितः निखिलहेयप्रत्यनीकत्वेन प्रतिपादितः समस्तकल्याणगुणाकरत्वेन रूपेण प्रतिपादितः नाम उभयलिङ्गरूपेण उपपादितः उभयलिङ्गरूपेण वर्तते अतः स्वापेक्षया अन्येभ्यः अयं विलक्षणः यतोहि तत्तादृशम् उभयलिङ्गं तं विहाय परमपुरुषं नारायणं विहाय अन्यस्य कस्यापि न भवति अतः सकलेतरविलक्षणः सकल इतरत् किं चेतनाचेतनात्मकप्रपञ्चः अतः स्वापेक्षया भिन्नरूपेण विद्यमानं यत् चेतनतत्त्वं वर्तते अचेतनतत्त्वं च वर्तते ताभ्यां द्वाभ्यामपि अयं सर्वथा विलक्षणः समस्तकल्याणगुणाकरः अतः अयं ज्ञानघनः आनन्दघनः इत्येवं रूपेण प्रतिपाद्यते अतः तदेकस्वरूपः ज्ञानानन्दैकस्वरूपः अन्यत् स्वरूपादिकं निखिलमपि तदायत्तम् अतः अयं परमपुरुषः सर्वदा ज्ञानघनरूपेण आनन्दघनरूपेण वर्तते अतः तत्स्वरूपः अयम् तस्मिन् विद्यमानाः सर्वेपि ये परं कल्याणगुणाः वर्तन्ते ते अनवधिकातिशय असङ्ख्येयाः गुणाः अपि अनवधिकाः अनवधिकातिशयाः एकैकोऽपि गुणः अपि तस्मिन् विद्यमान अतिशयः सावधिकः नास्ति अनवधिकः अवधिरहित गुणविशेषादिकं गुणसमूहादिकमपि इदम् इत्थम् एतावत् एव एकैकस्यापि गुणस्य अतिशयो नास्ति एकैकस्यापि गुणस्य अतिशयः इदम् इत्थम् एतावत् इति न प्रत्युत निरतिशयरूपेण वर्तते अनवधिकरूपेण वर्तते अवधिर्नास्ति तत्र अतः इयत्तारहित गुणविशेषाः गुणेषु विद्यमान अतिशयाः इयत्तारहित अतिशयादिकम् एकैकस्यापि गुणस्य अतः एते इयत्तारहित अतिशयादिविशिष्टाः गुणाः परमपुरुषस्य स्वभावसहजाः अपि गुणाः अनन्तरम् आगताः न समुत्पन्नाः न पूर्वं वयं गुणिनः न स्मः संस्कारादिना मन्दं मन्दं गुणिनः भवामः अतः अस्मासु ये परं गुणाः भवन्ति ते उत्पन्नाः गुणाः समागताः गुणाः परमपुरुषस्य गुणाः ते सर्वेपि गुणाः स्वभावसहजाः
उपदेशादिना वयं वात्सल्यादिगुणविशिष्टाः भवामः। दयार्द्रभावादिकमपि मन्दं मन्दं विशिष्टरूपेण कथाप्रस्तावादिकं ज्ञात्वा लोकादिपरिचयेन अस्मत्कृते तद्भवति। परमपुरुषस्य दयापि स्वाभाविकी, वात्सल्यमपि स्वाभाविकम्, एकैकोऽपि गुणः अपि स्वाभाविकः। दयापि इयत्तारहिता, वात्सल्यमपि इयत्तारहितम्। एवम् एकैकस्यापि गुणस्य अतिशयोऽपि अनवधिकः भवति। अतः अनवधिकातिशय स्वाभाविकगुणगणमण्डितः अयं परमपुरुषः। असंख्येयाः एते कल्याणगुणाः, तत्तादृशगुणा गुणगणाकरः। स्वसङ्कल्पानुविधाय स्वरूपस्थितिप्रवृत्तिभेद चिदचिद्वस्तु जातः। यत् स्वेन सह वर्तते चिदचिद्वस्तु प्रपञ्चः, तत्सर्वमपि सः स्वयं सञ्चालयति। स्वसङ्कल्पेनैव प्रत्येकस्य स्वापेक्षया इतरस्य स्वरूपं, स्थितिः, प्रवृत्तिः, लयः सर्वोऽपि एतदाधारेणैव भवति, स्वसङ्कल्पेनैव भवति। परमपुरुषसङ्कल्पायत्तः अपरिच्छेद्य स्वरूप स्वभाव अनंत महाविभूतिः। स्वापेक्षया सर्वथा भिन्नरूपेण विद्यमानः यः प्रपञ्चः वर्तते, सः प्रपञ्चः अपि एतस्य महाविभूतिरूपेणैव वर्तते। एषः महाविभूतिः कदापि एतस्मात् छिन्नः न भवति। अस्माकम् ऐश्वर्यादिकम् इदानीं भवति, अग्रे न भवति, कदाचित् आयाति, कदाचित् निर्गच्छति। परमपुरुषस्य विभूतिः सार्वकालिकः, पूर्वमेवपि आसीत्, इदानीमपि वर्तते, अग्रेपि भवति। अस्माकं नाशो भवति चेदपि वयं तद्विभूतिभूताः एव। कारणावस्थायामपि तद्विभूतिभूताः, कार्यावस्थायामपि तद्विभूतिभूताः। प्रपञ्चोऽपि एवमेव, अचेतनमपि एवमेव, चेतनोऽपि एवमेव। अतः अपरिच्छेद्य स्वरूप स्वभाव अनंत महाविभूतिः। एतन्महाविभूतिरूपेण तदीयं स्वरूपं कदापि स्वस्मात् भिन्नं न भवत्येव। एवं रूपेण विद्यमान महाविभूति। अतएव वयं तस्य शरीररूपेण स्मः। प्रपञ्चः एव सम्पूर्णरूपेण तदीयं शरीरम्। कारणावस्थायामपि तच्छरीरं, कार्यावस्थायामपि तच्छरीरम्। अतः परमपुरुषः विश्वशरीरः, विश्वस्वरूपः, विश्वरूपः। संपूर्णं विश्वमेव तदीय विभूतिरूपेण विद्यमानं। पर्वत महीधरादिकं निखिलमपि पाषाणादिकं सर्वं सस्यादिकं तरुगुल्मादिकं सर्वमपि तदीयं कार्यरूपेण दृश्यमानं, कारणरूपेण विद्यमानं निखिलमपि परमपुरुषस्य अपरिच्छेद्य महाविभूतिः। तत्स्वरूपे एव पूर्णरूपेण संघुष्टं, सम्बद्धम् इत्यर्थः। परमपुरुषेण सह वयं सर्वेपि सर्वदा सम्बद्धाः, तथापि अस्मद्गताः दोषाः तस्मिन् न भवति। यथा पूर्वाचार्याः सर्वेपि अस्माकं सहैव भवन्ति, तथापि अस्मासु विद्यमानाः दोषाः तेषु न भवन्ति। प्रत्युत तद्गताः गुणाः अस्मासु प्रसृताः भवन्ति। तथा परमपुरुषे तच्छरीरगताः दोषाः न गच्छन्ति। यथा वा
वयमपि जीवात्मानः अस्मच्छरीरगताः ये परं दोषाः वर्तन्ते, विकारादयः वर्तन्ते, बाल्ययौवनादि अवस्थाविशेषाः वर्तन्ते, ते अस्मासु जीवात्मसु न भवति। तथा परमपुरुषः अस्माभिः सह अस्माकं अचेतनशरीरादिभिः सह अपि वर्तते, सहैव वर्तते, मुख्यरूपेण वर्तते। तथापि अस्मद्गताः दोषाः परमपुरुषे लिप्ताः न भवन्ति। शरीरगताः प्रपञ्चगताः दोषाः अपि लिप्ताः न भवन्ति। एवं रूपेण सः परमपुरुषः समस्तचेतनाचेतनशरीरः विश्वरूपः नारायणः। एतत् प्रपञ्च सृष्ट्यादिकमपि सृष्टिस्थितिलयादिकमपि लीलया करोति। अतः सम्पूर्णप्रपञ्च लीलः, चेतनाचेतनात्मकप्रपञ्च लीलः, लीलोपकरणः। तदीयलीलायाः कृते इदं निखिलमपि स्वापेक्षया भिन्नं चेतनाचेतनात्मकप्रपञ्चः सम्पूर्णः अपि उपकरणरूपेण भवति। अतः लीलोपकरणविस्तारः एव प्रपञ्चः। एवं रूपेण परमपुरुषः नारायणः अत्र वेदेषु प्रतिपादितः। इतिहासपुराणादिसहितेषु साङ्गवेदेषु सः नारायणः परं ब्रह्म एव प्रतिपादितः विषयः। सः नारायणः प्रपञ्चलीलोपकरणः इति प्रतिपादितम्। कुत्र? वेदेषु इत्युक्तं खलु। अतः किञ्चिदिव तत्र विद्यमानं वाक्यादिकमपि उद्धृत्य दर्शयति। सर्वं खल्विदं ब्रह्म, इदं निखिलमपि ब्रह्म, ऐतदात्म्यमिदं सर्वम्, इदं सर्वमपि परमपुरुषात्मकं। सर्वम् इत्यस्य कृते सङ्कोचः एव नास्ति। सर्वमिति चेत् परमपुरुषभिन्नः सर्वोऽपि, नाम चेतनाचेतनात्मकप्रपञ्चः इत्यर्थः। अणुरेणुतृणकाष्ठादिषु सर्वत्रापि परमपुरुषः आत्मा, अतः ऐतदात्म्यम् इत्युक्तम्। इदं जगत् ऐतदात्म्यम्। तत्त्वमसि श्वेतकेतु, अतः त्वमपि तदेव असि, त्वं तदसि। येन मे के वदन्त्यग्निं मरुतोऽन्ये, येनमेव परमपुरुषमेव केचन मरुतः मरुतः इति वदन्ति, नाम वायुः इति वदन्ति, इन्द्रः इति वदन्ति। इन्द्रशरीरः परमात्मा एव सः, वायुशरीरः परमात्मा एव सः। अस्मच्छरीरः परमात्मानः एव वयं सर्वेपि, नाम मुख्यवृत्तः स एव। वयं सर्वेपि तच्छरीररूपेण विद्यमानाः। अतः एनमेव प्रजापतिं वदन्ति, इन्द्रं वदन्ति। शाश्वतं ब्रह्म अपरे ब्रह्म इति वदन्ति, चतुर्मुखब्रह्म इति वदन्ति। एनमेव ब्रह्म इति वदन्ति। इन्द्रादिकमपि सर्वं ब्रह्म इति खलु वदन्ति तदानीं। ज्योतिंषि शुक्लानि च यानि वेद, यानि लोके त्रयो लोका लोकपालास्त्री च। ज्योतिंषि शुक्लादीनि, शुक्लपक्षादीनि लोके त्रयो लोकाः, भूर्भुवस्वः इत्येवं रूपेण लोकस्य पालाः। त्रयः इत्युक्तम् उपलक्षणविधिः, सप्तलोकाः, चतुर्दशलोकाः सर्वेपि। त्रयः अग्नयः, आहिताग्निः,
इति वदति खलु तदानीं दक्षिणाग्निः आहवनीयाग्निः बार्हस नै लौकिक अग्नित्रयं भवति खलु गार्हपत्याग्निः अग्नित्रयमपि तदेव परं ब्रह्म आहुतयश्च पञ्च सर्वे वेदा देवकीपुत्र एव याश्च आहुतयः भवन्ति ताः अपि देवकीपुत्रः एव सर्वे देवाः देवकीपुत्र एव श्रीकृष्णः एव परमपुरुषः एव अतः त्वं यज्ञः त्वं वषट्कारः त्वमोङ्कारः परन्तपः इत्यादिरूपेण श्रुतिषु पुराणादिषु उपपाद्यते श्रुतिषु उपपाद्यते उपनिषत्सु ऋतधामाः वसुः त्वं वसूनां पूर्वः अपि त्वं प्रजापतिः अपि त्वमेव अतः इदं निखिलं जगत् तव शरीरं जगत्सर्वं शरीरं ते स्थैर्यं च वसुधातलम् अस्य वसुधातलस्य स्थिरता अपि त्वदाधारितमेव स्थिरं वसुधातलमिति चेत् त्वम् अस्ति अतः स्थिरं त्वं नास्ति चेत् इदं वसुधातलमपि स्थिरं न भवति यत्र स्थिरं तत्र वसुधातलं स्थिररूपेण वर्तते यत्र भवान् अस्थिरं करोति तदानीं वसुधातलम् अस्थिरं भवति भूकम्पादिद्वारा अग्निः अपि त्वमेव अग्निः कोपरूपेण अत्र वर्तते त्वमेव सोमरूपेण वर्तते अत्र प्रसादः इत्येवं रूपेण गृह्यमाणो भवति चन्द्रस्य दर्शनेन प्रसादो भवति खलु प्रसन्नता त्वमेव सोमरूपेण प्रसादरूपेण विराजमानः त्वमेव श्रीवत्सलक्षणः अपि त्वमेव चेत् कः त्वं श्रीवत्सलक्षणः एव सर्वं नाम अतः त्वमेव श्रीमन्नारायणः एव सर्वत्रापि विद्यमानः ज्योतिंषि विष्णुर्भुवनानि विष्णुः स्पष्टम् एतत् सर्वं गिरयः दिशः नद्यः तरुगुल्मादयः इत्यादिना पूर्वं प्रोक्तं खलु समुद्राः सर्वं यदस्ति यन्नास्ति च विप्रवरि यदिदानीं वर्तते दृश्यमानं वर्तते यदिदानीं नास्ति पूर्वमासीत् अग्रे भविष्यति सर्वं त्वमेव हे विप्रवर्य इति सम्बोधनम् इत्यादि सामानाधिकरण्यप्रयोगेषु त्वं गिरिः त्वं वषट्कारः इति सामानाधिकरण्यमस्ति खलु एकविभक्तिकत्वेन रूपेण अतः त्वमेव तत्र मुख्यवृत्तत्वेन रूपेण आत्मरूपेण वर्तते अतः निखिलमपि त्वदात्मकं त्वद्व्याप्यं त्वच्छरीरमेव इदं निखिलमपि अतः सर्वैः शब्दैः सर्वशरीरतया सर्वप्रकारं ब्रह्मैव अभिधीयते सर्वप्रकारकमेव ब्रह्म अत्र सर्वत्रापि उपपाद्यमानं भवति एवञ्च सर्वप्रकाररूपेण स्वयं परं ब्रह्म अवतिष्ठते इति कथनादेव हेतोः परमपुरुषः एव स्वयं बहु भविष्यति इत्येवं रूपेण यत् प्रतिज्ञावाक्यं वर्तते तदपि समन्वितं भवति अन्यथा वाक्यानां समन्वयः न भवति सर्वं ब्रह्मस्वरूपम् इत्येवं रूपेण उच्यते चेत् तादृशः अन्वयो न भवति सर्वं ब्रह्मस्वरूपात्मकम् इति कथनेनैव तद्भवति तदानीमेव चेतनाचेतनयोः भेदः चेतनानां मध्ये परस्परं भेदः चेतन अचेतनयोः भेदः परमपुरुषेण सह चेतनस्य भेदः परमपुरुषेण सह अचेतनस्य भेदः सर्वोऽपि सिद्धो भवति अतः अभेदोऽपि शरीरशरीरिभावाधारितः एव अभेदः तदानीं भेदोऽपि रक्षितो भवति भेदः अभेदोऽपि रक्षितो भवति भेदः अपि साधितो भवति
ಯದಿದಂ ನಿಖಿಲಂ ಜಗತ್ ತತ್ಸರ್ವಮಪಿ ಬ್ರಹ್ಮ ಪ್ರಕಾರಂ ಅತಃ ಪರಂ ಬ್ರಹ್ಮ ಬಹುಪ್ರಕಾರಮವತಿಷ್ಠತೆ ಅನೇಕ ಪ್ರಕಾರಮವತಿಷ್ಠತೆ ಕಾರಣಾವಸ್ಥಾಯಾಮಪಿ ಅನೇಕ ಪ್ರಕಾರಃ ಏವ ಸೂಕ್ಷ್ಮರೂಪೇಣ ಭವತಿ ನಾಮರೂಪವಿಭಾಗ ಅನರ್ಹ ಅವಸ್ಥಾವಿಶಿಷ್ಟವೇಷೇಣ ಭವತಿ ಸರ್ವಂ ಯತ್ ಪೂರ್ವಂ ಪ್ರತಿಪಾದಿತಂ ತದಾಧಾರೇಣೈವ ಇದಂ ಸರ್ವಮಪಿ ಉಪಸಂಹೃತ್ಯ ಅತ್ರ ಉಪಸಂಹಾರರೂಪೇಣ ಕೃತ್ವಾ ದರ್ಶಯತಿ ಏನೇ ಸರ್ವಶರೀರತೆಯ ಸರ್ವಪ್ರಕಾರಂ ಬ್ರಹ್ಮೈವ ಅಭಿಧೀಯತೆ ಇತಿ ಚ ಉಕ್ತಂ ಪೂರ್ವಂ ಸತ್ಯಸಂಕಲ್ಪಂ ಪರಂ ಬ್ರಹ್ಮ ಸ್ವಯಮೇವ ಬಹುಪ್ರಕಾರಂ ಸ್ಯಾಮಿತಿ ಸಂಕಲ್ಪಂ ಕರೋತಿ ಬಹುಭವೇಯಂ ಅಹಮೇವ ಸೋ ಕಾಮಯತ ಬಹುಸ್ಯಾಂ ಪ್ರಜಾಯೇಯೇತಿ ಇತಿ ಖಲು ಆಯಾತಿ ವಾಕ್ಯಂ ಸ್ವಯಮೇವ ವಿಭಜ್ಯ ತಸ್ಮಾತ್ ಭೂತಸೂಕ್ಷ್ಮಾದ್ವಸ್ತುನಃ ಮಹಾಭೂತಾನಿ ಸೃಷ್ಟ್ವಾ ಕಾರಣಾವಸ್ಥಾಯಾಂ ನಿಖಿಲಮಪಿ ಚೇತನಾಚೇತನरूपं जगत् सूक्ष्मरूपेण आसीत् इदानीं प्रपञ्चरूपेण भवति विस्तृतं भवति महाभूतानि स्वयमेव सङ्कल्पपूर्वकं सर्जनं करोति अहमेव बहुभवेयम् इति सङ्कल्पपुरस्सरं महाभूतानि सृष्ट्वा केवलं सर्जनमेव न करोति संपूर्णस्य भोक्तृवर्गस्यापि आत्मत्वेन रूपेण प्रवेशं करोति भोग्यजातस्यापि आत्मरूपेण भवति सर्वस्यापि नियन्त्रणं करोति नियमनं करोति प्रवेश्य तैः चिदचिदधिष्ठितैः महाभूतैः अन्योन्यसंसृष्टैः कृत्स्नं जगद्विधाय सम्पूर्णं जगत् एवं रूपेण सर्जनं करोति क्रमरूपेण करोति यथा परस्परं सर्वेषां संसर्गः भवेत् तथा कृत्वा एवं सर्जनं करोति जगद्विधाय सर्वस्वयमपि तत्सृष्ट्वा तदेवानुप्राविशत् इति तत्र प्रवेशमपि करोति आत्मत्वेन रूपेण प्रवेशं करोति केवलं तत्र प्रवेशः एषः परमपुरुषः केवलं तत्र भोगार्थं न भवति तत्र आत्मत्वेन रूपेण नियमनार्थं तत्र प्रवेशं करोति प्रविश्य परमात्मत्वेन अवस्थितं सर्वप्रकारं बहुप्रकारम् अवतिष्ठते परमात्मत्वेन रूपेण अवतिष्ठते सर्वप्रकारः अवतिष्ठते बहुप्रकारः अवतिष्ठते घटाः अपि अनेकाः अनेकप्रकारः वृक्षाः तरवः गुल्मालयः सरीसृपादयः सरितः समुद्राः अपि अनेके सर्वप्रकारः अयं परमपुरुषः अवतिष्ठते बहुप्रकार यदिदं महाभूतसूक्ष्मं वस्तु तदेव प्रकृतिशब्देनाभिधीयते महाभूतं वस्तु तदपि प्रकृति तदेव प्रकृतिः योऽयं चेतनः स एव पुरुषः भोक्तृवर्गसमूहः यो वर्तते भोक्ता इत्येवं रूपेण स एव पुरुषः प्रकृतिपुरुषशरीरः परमपुरुषः सूक्ष्मावस्थायां प्रपञ्चावस्थायामपि तौ च प्रकृतिपुरुषौ परमात्मशरीरतया परमात्मप्रकारभूतौ प्रकृतिपुरुषौ अतः तत्प्रकारः नाम प्रकृतिपुरुषप्रकारः परमपुरुषः परमात्मैव प्रकृतिपुरुषः इत्युच्यते प्रकृतिपुरुषशरीरः परमात्मा एव प्रकृतिपुरुषशब्देनापि उच्यमानः भवति प्रपञ्चशब्देनापि उच्यमानः भवति विश्वशब्देनापि अभिधीयमानः भवति अतः सर्वैः अपि शब्दैः स एव वाच्यः सो कामयत बहुस्यां प्रजायेयेति तत्सृष्ट्वा तदेवानुप्राविशत् वाक्यं सर्वं स्पष्टं पूर्वं व्याख्यातम् तदनुप्रविश्य सच्च त्यच्चाभवत् सच्छब्दवाच्यमपि तदेव अभूत् त्यच्छब्दवाच्यमपि तदेव अभूत् कारणवाच्यमपि अभूत् कार्यवाच्यमपि अभूत् सत्यत्यच्चाभवत् निरुक्तञ्च अनिरुक्तञ्च निलयनञ्च यस्य कस्यापि निलयनं वर्तते तदपि तदेव निलयनं नास्ति तदपि तदेव
निरूप्यमाणमपि तदेव निरूपयितुं न शक्यते तदेव अनिरूप्यमपि तदेव सत्यम् अनृतं सत्यम् अभवत् यत् सत्यं लोके विद्यमानं तदपि तदेव सत्यं न ऋतम् इत्येवं रूपेण वर्तते अनृतरूपेण वर्तते तदपि तदेव नाम घटपटादयोऽपि स एव जीवः इत्येवं रूपेण उच्यमानः यः नित्यः वर्तते सोऽपि स एव सत्यञ्च तदेव ऋतञ्च तदेव अनृतञ्च तदेव सत्यञ्च अनृतञ्च सत्यमभवत् चेत् परं ब्रह्म अभवत् सत्यशब्दवाच्यः नारायणः एव सत्यमपि ऋतमपि अनृतमपि सर्वमपि इति स्पष्टरूपेण श्रुतिवाक्यं सर्वत्रापि उपपादयति अतः दर्शयति विज्ञानञ्च अविज्ञानञ्च सत्यञ्च अनृतञ्च सत्यमभवति इति पूर्वोक्तं सर्वम् अनया श्रुत्या अनयैव श्रुत्या अनया श्रुत्या व्यक्तं नाम स्पष्टरूपेण ज्ञायमानं वर्तते अतः परमपुरुषः नारायणः एव सोपब्रह्म साङ्गवेदप्रतिपाद्यः इति तमर्थतत्त्वमेव अत्र वेदार्थसङ्ग्रहे अभिधाय अस्मत्कृते उपदिष्टं प्रतिपादितं बोधितं तत्तादृशस्य परमपुरुषस्य प्राप्त्यर्थम् उपायाः अत्र प्रतिपादिताः कः उपायः स एव उपायः इति ब्रह्मप्राप्त्युपायः यः अत्र ग्रन्थे श्रुतीतिहासपुराणादिषु प्रतिपादितः अर्थविशेषः सङ्गृहीतः तमेव इदानीं पुनः उपसंहारसमये सङ्गृह्यापि प्रतिपादयति तत् कथमिति अग्रिमे वर्गे आलोकयामः ब्रह्मप्राप्त्युपायश्च इत्यारभ्य एतावत्पर्यन्तं पारायणम्